हर हर महादेव। अपारकरुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। ॐ श्रीगुरुभ्यो नमः। शुक्लां वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। ॐ भूः ॐ भुवः ॐ स्वः ॐ जनः ॐ तपः ॐ सत्यम् अमोपात्ता समस्तदुरितक्षयद्वारा श्रीपरमेश्वरप्रीत्यर्थम् अद्य पूर्वोक्ते एवं गुणसकलविषयविष्टायास्यां वर्तमानायाम् अद्य अमावास्यायां पुण्यतिथौ अमावास्यायां शुभतिथौ श्रीपरमेश्वरप्रीत्यर्थं भारद्वाजगोत्रोद्भवस्य पुनर्वसुनक्षत्रे मिथुनरासौ जायाः अक्षयानाम्न्याः यजमान्याः पेरुमाल् गोत्रोद्भवस्य मूलानक्षत्रे धनुरासौ जातस्य शक्तिशिवशर्मणः यजमानस्य नक्षत्रे वृश्चिकरासौ जातस्य युवराजनामधेयस्य भारद्वाजगोत्रोद्भवस्य महानक्षत्रे सिंहरासौ जातस्य कन्नन् कुटुम्बं शर्मणः यजमानस्य कौण्डिन्यगोत्रोद्भवस्य महानक्षत्रे सिंहरासौ जातस्य अर्चनानाम्न्याः यजमान्याः मौद्गल्यगोत्रोद्भवस्य आश्लेषा नक्षत्रे कर्कटकरासौ जातस्य सबरीश मणिकण्ठशर्मणः यजमानस्य भारद्वाजगोत्रोद्भवस्य रेवती नक्षत्रे मीनरासौ जातायाः अलर्मेलमङ्गै सुब्रह्मण्यं नामधेयस्य यजमानस्य कौण्डिन्यगोत्रोद्भवस्य उत्तराषाढा नक्षत्रे मकररासौ जातस्य श्रीविद्या रविचन्द्रशर्मणः यजमानस्य कौशिकगोत्रोद्भवस्य आश्लेषा नक्षत्रे कर्कटकरासौ जातस्य सौर्यादिशर्मणः यजमानस्य कौण्डिन्यगोत्रोद्भवस्य हस्तनक्षत्रे कन्यारासौ जातायाः प्रभानाम्न्याः यजमान्याः आत्रेयगोत्रोद्भवस्य महानक्षत्रे सिंहरासौ जातस्य रङ्गनाथशर्मणः यजमानस्य कोङ्गुवेलान् गोत्रोद्भवस्य महानक्षत्रे सिंहरासौ जातस्य विक्रम नामधेयस्य यजमानस्य हरितगोत्रोद्भवस्य उत्तराषाढा नक्षत्रे मकररासौ जातस्य गोपालः यजमानस्य भरद्वाज गोत्रोद्भवस्य हस्तनक्षत्रे कन्यारासौ जातस्य वेङ्कटरमणमूर्तिशर्मणः यजमानस्य कौण्डिन्यगोत्रोद्भवस्य अनुराधा नक्षत्रे वृश्चिकरासौ जातायाः विद्यानाम्न्याः यजमान्याः आवयोः सहकुटुम्बयोः क्षेमस्थैर्य धैर्य वीर्य विजय शौर्य भय आयुरारोग्य आनन्दाय ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाम्यमोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यानुसिद्ध्यर्थम् अनुष्ठित अन्नदानकर्मणः पूर्णफलसिद्ध्यर्थं रामनाथेश्वर कृपाकटाक्षसिद्ध्यर्थम् अद्यदिने यथाशक्ति अमावास्य पुण्यकाले अन्नदानाख्यं करिष्ये अन्नदानाख्य महामङ्गलकर्माणि करिष्ये।